वार्तावल्याम् अहं भवतः हार्दं स्वागतं करोमि। गङ्गानाथ झा परिसरः यः अस्ति वस्तुतः केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरेषु विशिष्टः कश्चन परिसरः अस्ति। एतस्य इतिहासानुसारं वैशिष्ट्यम् अथ तत्र शोधादिदृष्ट्या वैशिष्ट्यं यदस्ति तद् वस्तुतः अहं भवद्मुखादेव श्रोतुकामः। नमस्कारः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य 13 परिसराः वर्तन्ते। तेषु अन्यतमः अयं परिसरः वर्तते। अयं परिसरः शोधदृष्ट्या वैशिष्ट्यम् आदधाति। अस्य परिसरस्य स्थापना 43-उत्तर-19-शततमे वर्षे सञ्जाता। मूलरूपेण अयं परिसरः गङ्गानाथ झा रिसर्च् इन्स्टिट्यूट् इति नाम्ना स्थापितः। अस्य संस्थानस्य स्थापने तात्कालिकानां महतां विदुषाम् आचार्याणाम् अवदानम् आसीत्। तेषु वरिष्ठाः आसन् महामना पंडित मदन मोहन मालवीयाः, सर्वपल्ली डॉक्टर राधाकृष्णन् महोदयाः, तात्कालिकाश्च अतीव अग्रगण्याः विद्वांसः, नेतारः, प्रशासकाश्च, अपि च गङ्गानाथ झा महोदयानां परिवारसदस्याः। एवम् अस्य परिसरस्य स्थापना आसीत्। आरम्भकालतः अयं परिसरः शोधकेन्द्ररूपेण प्रतिष्ठितः आसीत्। प्रारम्भकालतः अस्मात् परिसरात् एका अतीव प्रतिष्ठिता जर्नल् आफ् दि गङ्गानाथ झा रिसर्च् इन्स्टिट्यूट् इति नाम्नी शोधपत्रिका प्रकाश्यमाना आसीत्, अस्ति च इदानीमपि। अपि च अस्मात् परिसरात् हस्तलेखम् आश्रित्य पुनश्च शोधकर्म आश्रित्य बहूनि कार्याणि सञ्जायमानानि आसन्। तानि इदानीमपि अनुवर्तन्ते। तानि अतिरिच्य नूतनाः बहवः उपक्रमाः अस्मिन् परिसरे आरब्धाः वर्तन्ते। वस्तुतः तत्र IKS नाम भारतीयज्ञानपरम्परा नाम अस्ति। तस्य एव अपि पाठ्यक्रमस्य इदानीम् अत्र एव आरम्भः जायमानः अस्ति। तस्मिन् विषये कृपया विशिष्य ज्ञापयतु। यतोहि नाम साधारणी प्रतिपत्तिः भवति यत् नाम ज्ञानपरम्परायामेव तत्र यानि शास्त्राणि इदानीम् अध्याप्यमानानि सन्ति, यथा नाम वेदः, व्याकरणं, साहित्यं वा, तर्हि अत्र IKS नाम्ना यत्किमपि पाठयिष्यते तत्र विशिष्टं किं स्यात्? वस्तुतः अस्मिन् वर्षे अस्माकं परिसरे एकं भारतीयज्ञानपरम्पराकेन्द्रं स्थापितम्। अनेन केन्द्रेण अस्माभिः नूतनाः उपक्रमाः सङ्कल्पिताः वर्तन्ते। तेषु प्रथमः एकः उपक्रमः आरब्धः, MA इन् संस्कृत। तत्र IKS इति भारतीयज्ञानपरम्पराम् अपि आश्रित्य विशेषज्ञताक्षेत्रम् अस्माभिः एकम् इतोपि विकल्परूपेण प्रदत्तं वर्तते। पुनः अन्यशाखास्तु वर्तन्ते एव। वेदः, साहित्यं, व्याकरणं, दर्शनम्, एताः विशेषज्ञताशाखाः सन्ति। ताभिः सह भारतीयज्ञानपरम्परा विशेषज्ञताशाखा एका अपरापि स्थापिता वर्तते। आरम्भे MA संस्कृत मध्ये एकः उपक्रमः, एकं विशेषज्ञताक्षेत्रम् अस्ति। अनन्तरं शनैः अस्माभिः डिप्लोमा पाठ्यक्रमाः अपि च IKS विषयम् आदाय MA पाठ्यक्रमः, स्वतन्त्रः पाठ्यक्रमः अपि इदानीं योजनायां वर्तते। तत्रापि अस्माभिः कार्याणि क्रियन्ते। एवम्। अतः IKS इत्येतत् अतिरिच्य अपि नाम सिविल् सर्विसेज् इत्येतदर्थम् अथ नाम विधिविषयमपि अङ्गीकृत्य, आधुनिकविधिविषयम् अङ्गीकृत्य अपि तत्र नाम पाठ्यक्रमाः नाम आरब्धाः सन्ति अन्येषु परिसरेषु। तर्हि तद्दिशा अपि भवान् तत्र किमपि दर्शकान् तत्र विज्ञापयेत् तर्हि तेपि लाभान्विताः स्युः मन्ये, ते अपि विशिष्य अवगच्छेयुः यत् एतदपि अवश्यम्। वस्तुतः अस्माकं विश्वविद्यालयः भारतीयज्ञानपरम्पराक्षेत्रे नैकान् पाठ्यक्रमान् आरब्धुम् इच्छति। तस्यां दिशि अत्र एकं केन्द्रं स्थापितम्। एतेन सहैव अस्माकं परिसरेषु अपि एतादृशाः पाठ्यक्रमाः आरब्धाव्याः इति धिया लक्ष्मणपुरी परिसरात् अस्माभिः BA सिविल् सर्विसेस् इति एकः पाठ्यक्रमः, पुनः जयपुरपरिसरात् LLB इति पाठ्यक्रमः आरभ्यते। तत्र LLB इति पाठ्यक्रमे भारतीयज्ञानपरम्पराम् आश्रित्य भारतीया या न्यायप्रणाली आसीत्, भारतीया या सामाजिकी व्यवस्था,
नीतिव्यवस्था, दण्डनीतिव्यवस्था, न्यायप्रणाली च आसीत्। तां व्यवस्थामपि आश्रित्य नूतनः यः पाठ्यक्रमः वर्तते विधिक्षेत्रस्य सोऽपि युक्तः वर्तते। अतः तादृशः एकः अयं नूतनः उपक्रमः वर्तते। एवमेव BA सिविल् सर्विस् इति द्वारा अस्माभिः संस्कृतेन सह भारतीयविद्याः अपि पाठ्यन्ते। अपि च ये अस्यां दिशि गन्तुकामाः युवानः सन्ति ते अत्र स्नातक अध्ययनक्रमे भारतीयज्ञानपरम्पराम् अपि पठिष्यन्ति। एतेन सह आधुनिकविषयाः ये सन्ति ते ये सिविल् सेवायाम् अपेक्षिताः तेषामपि अध्यापनं भविष्यति। अपि च संस्कृतशास्त्रेष्वपि एकं शास्त्रं किमपि आदाय तेषां दक्षता अपि भविष्यति। नैकविधाः उपक्रमाः अस्माकं विश्वविद्यालयपक्षतः अस्माकं माननीयानां कुलपतिमहोदयानां यः सङ्कल्पः वर्तते तं सङ्कल्पम् आश्रित्य अस्माभिः उपक्रमाः क्रियमाणाः सन्ति। इदानीम् आरम्भिकः कालः वर्तते। शनैः शनैः अस्यां दिशि प्रगतिः भविष्यति। आचार्य, वस्तुतः केन्द्रीयसंस्कृतविश्वविद्यालयः नाम एवं विधान् उपक्रमान् तत्र नाम आरब्धवान् एव, परन्तु मम प्रश्नः अस्ति यत् कथमिव एतेषां पाठ्यक्रमाणां पाठनं नाम सर्वथा संस्कृतेनैव स्यात्, यतोहि नाम विश्वविद्यालयः संस्कृतस्य अस्ति, साक्षात् संस्कृतस्य, परन्तु यदा नाम सिविल् सर्विसेस् इत्येतदर्थं यदि छात्राः अत्र आगताः भवेयुः तर्हि तत्र आवश्यकता न भवति सर्वं संस्कृतमेव नाम उत्तरेयुः ते, एवं तथा आवश्यकता न भवति। नाम प्रश्नत्रयं वा नाम 50% 50% नाम स्वभाषायां लिखितुं शक्नुवन्ति ते उत्तराणि, अथ 50% एव नाम संस्कृतेन। तर्हि कथमिव तेषाम् अध्यापनं भवेत्? अस्माकं यत् संस्थानं तद् पारम्परिकपाठ्यक्रमांस्तु चालयत्येव, तत्र माध्यमरूपेण संस्कृतमेव वर्तते। किञ्च एते ये नूतनाः पाठ्यक्रमाः तत्र अस्माभिः संस्कृतमाध्यमस्य आग्रहः न क्रियते। एवं किञ्च ये छात्राः अत्र पठिष्यन्ति तेषां संस्कृतज्ञानमपि सम्पादयिष्यते। अपि च BA सिविल् सर्विस् मध्ये ये आगच्छन्ति तैः संस्कृतविषयः IS परीक्षायां स्वीकर्तुं शक्यः। तर्हि संस्कृतं तैः अध्येतव्यम्। अतः सिविल् सेवायां संस्कृतस्य यादृक् अध्ययनम् अपेक्षितं, यथा अध्ययनम् अपेक्षितं तत्र अस्माकं बलं भवति। पुनश्च ये अनिवार्याः विषयाः, आधुनिकाः विषयाः तत्र ये समाजशास्त्रस्य स्युः, राजनीतिविज्ञानस्य स्युः, भारतीयसंविधानस्य स्युः, अर्थशास्त्रस्य स्युः, अर्थव्यवस्थायाः कृते स्युः, अन्ताराष्ट्रीयसम्बन्धाः स्युः, अपि च तेषां तार्किकी परीक्षा भवेत्, प्राशासनिकी योग्यता भवेत्, गणितीययोग्यता भवेत्, आङ्ग्लयोग्यता भवेत्, सा सर्वापि योग्यता अस्माभिः सम्पादयिष्यते। अस्माकं विश्वविद्यालयस्य अयं सङ्कल्पः। तत्र लक्ष्यं वर्तते संस्कृत अधीयानाः छात्राः अथवा सिविल् सेवायां गन्तुकामाः छात्राः अपि संस्कृतेन सम्बद्धाः स्युः। तर्हि उभयथा अयं पाठ्यक्रमः उपकरिष्यति। ये संस्कृतछात्राः तेपि अत्र प्रवेष्टुम् अर्हन्ति, ये च आधुनिकाः अन्यविधे क्षेत्रे अधीयानाः वर्तन्ते ते अत्र आगत्य संस्कृतविषयम् अधीत्य अस्माकं विश्वविद्यालयद्वारा अस्यां दिशि ते गन्तुं प्रभवन्ति। अपि च माध्यमस्य तत्र आग्रहः नास्ति, केवलं संस्कृतविषयाः यावन्तः ते यावत् संस्कृतं तैः ज्ञातव्यं तावत् संस्कृतं तेषां कृते बोध्यते। एवमेव अस्माभिरपि अत्र MA पाठ्यक्रमः यः सञ्चाल्यते तत्रापि तथा आग्रहः नास्ति। यथा MA पाठ्यक्रमः अन्यत्र वर्तते तथा माध्यमरूपेण अत्रापि किञ्चित् अधिकम् अस्माभिः न आरोप्यते। अतः किञ्चित् न्यूनतमं तु संस्कृतम् अस्माभिः पाठ्यते, ते तु पठिष्यन्ति, योग्यता तु तेषां सम्पादयिष्यते। एवमेव ला मध्येपि यः पाठ्यक्रमः तत्रापि संस्कृतविषयाः ये सन्ति केचन धर्मशास्त्रीयाः ग्रन्थाः, स्मृतिविषयाः, तेषां किञ्चित् अध्ययनार्थं योग्यता सम्पादनीया संस्कृतस्य। किञ्च सम्पूर्णस्य पाठ्यक्रमस्य माध्यमं संस्कृतं भवति इति नास्ति, विकल्पः वर्तते। आङ्ग्लमपि अस्ति, हिन्दी अपि अस्ति। इदानीं भारतीयभाषाः अपि प्रोत्साहनीयाः। शनैः शनैः अस्माभिः सर्वत्र पाठ्यक्रमः कर्तुम् अवसरः यथा भवेत् तथा कल्पयिष्यते। किञ्च इदानीं तु भाषात्रयं वर्तते, संस्कृतम्, आङ्ग्लं, हिन्दी। अपि च संस्कृतस्य पूर्णतया माध्यमम् अनिवार्यं नास्ति। बहुशः धन्यवादः आचार्य। भवता तत्र विशिष्य वार्तावली साक्षात्कारार्थं समयः कल्पितः। एतदर्थम् अहं वार्तावलीपक्षतः विशिष्य पुनरपि धन्यवादवचांसि प्रकटयामि। नमस्करोमि च अत्र भवन्तं पुनरपि। नमस्कारः।